कृष्णाष्टकम् वसुदेवसुतं देवं कंसचाणूरमर्दनम् देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम् आतसी पुष्पसङ्काशं हारानूपुरशोभितम् रत्नाकङ्कणकेयूरं कृष्णं वन्दे जगद्गुरुम् कुटिलालका संयुक्तं पूर्णचन्द्रनिभाननम् विलसत्कुण्डलधरं कृष्णं वन्दे जगद्गुरुम् मन्दारगन्धा संयुक्तं चारुहासं चतुर्भुजम् बरुःपुष्पभूष्टङ्गं कृष्णं वन्दे जगद्गुरुम् उत्पुल्लापद्मपत्राक्षं नीलजीमुतसन्निभम् यादवानां शिरोरत्नं कृष्णं वन्दे जगद्गुरुम् रुक्मिणीकेलिसंयुक्तं पीताम्बरसुशोभितम् अवाप्ततुलसीगन्धं कृष्णं वन्दे जगद्गुरुम् गोपिकानां कुचद्वन्द्वकुङ्कुमाङ्कितवक्षसम् श्रीनिकेतं महेश्वासं कृष्णं वन्दे जगद्गुरुम् श्रीवत्साङ्कं महोरस्कं वनमाला विराजितम् शङ्कुचक्रधरं देवं कृष्णं वन्दे